शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। नूतन जलधर रुचये गोपवधूटीदुकूलचौराय तस्मै कृष्णाय नमः। संसारमहीरुहस्य बीजाय चूडामणि कृतविधुर्वलयी कृतवासुभिः भवो भवतु भव्याय लीलाताण्डवपण्डितः। तर्हि आप्तो किम् आप्तेष्टे किं विध्यर्थः आप्तेष्टत्वम् एव विध्यर्थः इत्यादिकं जातम्। आप्तः नाम वेदः, नाम तत्र आप्तः नाम वेदः इति न, आप्तोच्चरितत्वात् वेदः प्रमाणम् इति उच्यते। इदानीम् आशंका, यस्तु वेदे पौरुषेयत्वं नाभ्युपैति तं प्रति विधिरेव तावत् गर्भः इव श्रुतिकुमार्याः पुंयोगे मानम्। तर्हि यस्तु वेदे पौरुषेयत्वं नाभ्युपैति नाम केचन वेदस्य अपौरुषेयत्वं कथयन्ति। पुस्तकस्य स एव पक्षः अधिकतया अस्ति। नैयायिकास्तु तत्र वेदस्य पौरुषेयत्वमेव कथयन्ति, ते तु न अङ्गीकुर्वन्ति। एते किं वदन्ति, नाभ्युपैति, ये तु वेदस्य पौरुषेयत्वं न अङ्गीकुर्वन्ति तं प्रति किमुच्यते, विधिरेव तत्र प्रमाणम्। कथम् इति चेत् तत्र विधिः नाम केनचित् विधीयते खलु, केनचित् इच्छया विधीयते, तर्हि तत्र कश्चित् उपदेष्टा स्यात्, तेन विना विधिरेव न सम्भवति। ततः च विधिरेव तत्र किं श्रुतिकुमार यथा गर्भिणी स्त्री अस्ति, किं पुमान् विना सा गर्भिणी भवितुम् अर्हति वा, न भवति। तर्हि गर्भिणी स्त्री एव यथा वा पुंयोगे मानं पुरुषस्य सत्तायां तत् सम्बन्धे च यथा वा गर्भिणी स्त्री एव मानं, तद्वत् श्रुतिकुमारी एव ईश्वरस्य सत्त्वे प्रमाणम्। यतः नाम वक्तुरभावे, वक्त्रेच्छायाः अभावे तत्र विधिरेव न सम्भवति इति कृत्वा अत्र तदेव उच्यते, तावत् गर्भः इव, यथा गर्भः एव कुमार्याः पुंयोगे मानं, तद्वत् श्रुतिकुमार्याः पुंयोगे पौरुषेयत्वे श्रुतिः एव तत्र विधिरेव तत्र प्रमाणम्। गर्भः यथा वा कुमार्याः पुं सम्बन्धे प्रमाणं, तद्वत् विधिः, वेदे यः विधिः अस्ति, इदानीं वेदः श्रुतिकुमारी जाता, तत्र तस्याः विधि यथा कुमार्याः गर्भः, तद्वत् श्रुतौ गर्भवत् अस्ति विधिः, इदं पुंयोगे पौरुषेयत्वे तत् प्रमाणं भवति इति उच्यते। श्रुतिकुमार्याः पुंयोगे मानम्। तर्हि पुनराशंका क्रियते, न च कर्तृस्मरणं बाधकं, नाम वेदः अपौरुषेयः अस्पर्यमाणकर्तृकत्वात् इत्यनुमानेन अपौरुषेयत्वं साध्यते। वेदः अपौरुषेयः अस्मर्यमाणकर्तृकत्वात्, स्मर्यमाणकर्तृकत्वे पौरुषेयत्वम् इदानीं ज्ञायते। किं यथा ततो जयमुदीरयेत्, किं उच्यते, तत् न स्मरामि, भवतु यत्किञ्चित् क्रियते स्कृत्य नरञ्चैव नरोत्तमं देवीं सरस्वतीं व्यासम् उदीरयेत् इत्येवं रीत्या तत्र सः शब्दः भवति, अयं जनः इदं कार्यं करोति, इमां कृतिं करोति इत्येवं रूपेण। तद्वत् स्मर्यमाणकर्तृकत्वम् अस्ति चेत् पौरुषेयत्वं, प्रकृते तु स्मर्यमाणकर्तृकत्वम् अस्मर्यमाणकर्तृकत्वात् वेदः अपौरुषेयः इति यदि साध्यते, तदा उच्यते कपिलकणादादिभिः अद्यपर्यन्तं कर्तृस्मरणस्यैव प्रतीयमानत्वात् इति चेत् तथा न। कपिल महर्षिः नाम सांख्यदर्शनस्य प्रवर्तकः, कणादमुनिः तावत् वैशेषिकदर्शनस्य। तैस्तु किं स्मर्यते, कश्चित् तत्र वक्ता अस्ति,
नाम ईश्वरेणैव वेदः रचितः इति वेदोक्तं वेदः उक्तः इति तैरुच्यते। अतः अस्माकं सम्प्रदाये तु स्मर्यमाणकर्तृकत्वम् अस्ति। अतः अस्मर्यमाणकर्तृकत्वेन हेतुना पौरुषेयत्वं साध्यते इत्युक्तौ तथा न, अस्माकं स्मर्यमाणकर्तृकत्वेन पौरुषेयत्वं साध्यते, अपौरुषेयत्वं न भवति अत्र। तर्हि किं जातम् इदानीं तत्र स्मर्यमाणकर्तृकत्वात् तत्र पौरुषेयत्वम् अस्ति एव, अपौरुषेयत्वम् अस्मर्यमाणकर्तृकत्वम् इति नास्ति, नाम स्वरूपासिद्धिः। स्वरूपासिद्धिः तथा न। वेदः अपौरुषेयः अस्मर्यमाणकर्तृकत्वात् इत्युक्तं। वेदे अस्मर्यमाणकर्तृकत्वं स्यात्, किन्तु अस्माकं तु स्मर्यमाणकर्तृकत्वम् अस्ति। अस्मर्यमाणकर्तृकत्वस्य अभावः, तर्हि स्वरूपासिद्धिरूपदोषः अस्ति इति कृत्वा तेन हेतुना तत्र अपौरुषेयत्वं न साधयितुं शक्यते इति उच्यते। अन्यथा स्मृतीनामपि अकर्तृत्वापत्तेः यदि एवं रूपेण उच्यते तर्हि स्मृतीनामपि अकर्तृकत्वं स्यात्। किमर्थं? श्रुतिः आधारीकृत्यैव स्मृतिरपि रच्यते। तत्रापि न कुत्रचित् कदाचित् स्मर्यते, कर्ता न स्मर्यते, तत्र न दृश्यते अयम् अस्य कर्ता इति। मनुस्मृतेः कर्ता इति मनुस्मृतौ न भवति। अस्माभिः तत्र उच्यते सम्प्रदाये यत् इयं स्मृतिः मनुना रचिता इति। एवं प्रतिमन्वन्तरं चैषा श्रुतिरन्या विधीयते इत्यपि द्रष्टव्यम्। प्रतिमन्वन्तरमपि अन्या श्रुतिर्विधीयते इति भिन्नत्वमेव दृश्यते। पूर्वमन्वन्तरे विद्यमाना श्रुतिः अन्यस्मिन् मन्वन्तरे न विद्यते इत्यपि अस्ति। अतः अन्या श्रुतिर्विधीयते नाम केनचित् उच्यते खलु नित्या नास्ति इत्यभिप्रायः। अग्रे गत्वा शब्दस्य अनित्यत्वमपि उपस्थाप्यते। नित्या नास्ति वेदः, नित्यः नास्ति। एवं स्वयंभूरेष भगवान् वेदो गीतस्त्वया पुरा शिवादि ऋषिपर्यन्ताः स्मर्तारोस्य न कारकाः इति अस्ति। इदं स्वीकृत्य न कारकाः स्मर्तारः इत्यस्ति खलु, अतः कारकत्वं नास्ति, नाम कर्तृकत्वं नैव ज्ञायते खलु इति चेत् इदं सर्वमपि किमुच्यते इति तु वेदस्य स्तुतिमात्रं नाम अर्थवादः। वेदस्य प्राशस्त्यं बोधयन्तः एव भवन्ति, न तु तस्य तत्र वास्तुगत्या यः वास्तविकः अर्थः सः न ग्राह्यः इति। न च पौरुषेयत्वे भ्रमादिसम्भवात् अप्रामाण्यं स्यात्। तर्हि पौरुषेयत्वाङ्गीकारे कः दोषः इत्युक्तौ किं तत् प्रमाद विप्रलिप्सा कर्णापटुत्वादि दोषाः भवन्ति इति उच्यते। तर्हि तत्सर्वं कस्य भवन्ति? अस्मदादीनां भवति, न तु नित्यसर्वज्ञेश्वरस्य। नित्यज्ञानवतः ईश्वरस्य तथा नास्ति, सः सर्वज्ञः, तस्य कदापि भ्रम एव न भवति। तर्हि नित्यसर्वज्ञत्वेन निर्दोषत्वात्, ईश्वरस्तु नित्यसर्वज्ञः, अतः क्लेशः नास्ति। अत एव पुरुषान्तरस्य भ्रमादिसम्भवात् न कपिलादेरपि कर्तृत्वं वेदस्य, कपिलादेरपि तत्र कर्तृत्वं नास्ति। किञ्च एवमेव अनेनैव, किञ्च इत्यनेन किम् एडिशनल् किमुच्यते? यथा वेदस्य पौरुषेयत्वं साधितं तेनैव तत्रैव एकस्मिन्नेव प्रयत्ने वर्णानामेव अनित्यत्वस्य वक्ष्यमाणत्वात् सुतरां तत्सन्दर्भस्य वेदस्य अनित्यत्वम् इति संक्षेपः। अत्रैव कश्चन सिद्धान्तः अप्युक्तः। वर्णानाम् एव अनित्यत्वं, वेदः नाम कः? वर्णानां समुदायः, तर्हि वेदोऽपि अनित्यः एव। इदानीं मीमांसकानाम् इदम् उपरि खण्डनं, तैस्तु वेदस्य शब्दस्य च नित्यत्वमेव अङ्गीक्रियते, अत्र तु अनित्यत्वं जातम्। तर्हि पुनः उपादानस्य चाध्यक्षं प्रवृत्तौ जनकं भवेत्। प्रवृत्तौ इदं सर्वम् आगतवतः प्रवर्तकं ज्ञानं किम्, अतः विध्यर्थः कः, निषेधार्थः कः इत्यादिकं सर्वं विचारितं। तथा च उच्यते उपादानं नाम किं? समवायिकारणं। समवायिकारणस्य अध्यक्षं नाम प्रत्यक्षं प्रवृत्तौ कारणं भवेत् जातम्। निवृत्तिस्तु भवेत् द्वेषात् दुष्टसाधनतादयः। निवृत्तिः दुष्टसाधनता ज्ञानस्य निवृत्तिं प्रति जनकत्वम् अन्वयव्यतिरेकाभ्याम् अवधारितम्। इदमपि अस्ति। यत्र इष्यते इष्टसाधनता ज्ञानं यत्र तत्र प्रवृत्तिः, यत्र दुष्टसाधनता ज्ञानं ततः निवृत्तिः। यथा सर्पादौ दुष्टसाधनता अस्ति। किमर्थं? किं दुष्टं? मरणं दुष्टं, मरणं द्विष्टम्। अतः दुष्टसाधनत्वं सर्पदंशने अस्ति। अतः सर्पदंशने अस्माकम् इच्छा नास्ति, द्वेषः अस्ति इति कृत्वा सर्पस्य समीपे न गच्छामः, ततः निवर्तामहे। यत्नो जीवनयोनिस्तु सर्वदाति इन्द्रियो भवेत्। यत्नः पुनः अन्यः अस्ति। अन्यः कः? जीवनयोनिः इति।
नाम इदानीम् अस्माभिः सुप्यते चेदपि अस्माकं श्वासप्रश्वासादिकं भवति, सापि क्रिया एव। तत् कस्मात् भवति इत्युक्तौ जीवनयोनि यत्नः इति उच्यते। जीवनयोनि यत्नः यावज्जीवनम् अनुवर्तते तस्य जीवनयोनि यत्नः। इदं किं जीवनयोनिः, अस्माकं प्राणधारणार्थं तत् कारणं भवति। अयं प्रयत्नः कियत्पर्यन्तं भवति, यावत्पर्यन्तं प्रारब्धं भवति तावत्पर्यन्तं स्वतः भवति। स च अतीन्द्रियः, अयं च यत्नः अतीन्द्रियः। तत्र प्रमाणमाः शरीरे प्राणसञ्चारे कारणं परिकीर्तितः। प्राणसञ्चारो हि अधिकश्वासादिः यत्नसाध्यः। इत्थञ्च प्राणसञ्चारस्य सर्वस्य यत्नसाध्यत्वानुमानात् प्रत्यक्ष यत्नबाधात् अतीन्द्रिययत्नसिद्धिः। नाम प्राणसञ्चारः नाम इदानीम् अस्माभिः यत् प्रयत्नपूर्वकं प्राणायामादिकं क्रियते तत्र किमस्ति, अत्र यत्नः अपेक्षते। तर्हि अस्य यत्नपूर्वकत्वं प्रत्यक्षतः सिद्धं। किन्तु यत् अनायासेन सहजसिद्धतया यः प्राणस्य किं निश्वासप्रश्वासादिकं भवति तत्र तत्तु न ज्ञायते अस्माभिः, तत्तु अस्माभिः यत्नपूर्वकं न क्रियते। तर्हि सः यत्नः सहजतया भवत्येव, तत्तु अनुमीयते। सः एव जीवनयोनिः यत्नः इति उच्यते। अग्रे बहु अस्ति वा? अग्रे किमस्ति? अतीन्द्रियं गुरुत्वं स्यात् पृथिव्यादिद्वये तु ततो अनित्ये तदनित्यं स्यान्नित्ये नित्यमुदाहृतं तदेवासमवायि स्यात् पतनाख्येतु कर्मणि। अत्र किमपि वक्तव्यं नास्ति। अनित्यद्व्यणुकादौ गुरुत्वं तद्गुरुत्वम् अनित्यं, नित्यः परमाणौ नित्यं, नित्ये परमाणौ नित्यं गुरुत्वम् इति अनुवर्तते। गुरुत्वं नित्यगतं नित्यम्, अनित्यगतम् अनित्यं। तद्गुरुत्वम् असमवायि कथं, किं प्रति? पतनाख्यकर्म, आद्यपतनासमवायिकारणं गुरुत्वं। द्रवत्वं सांसिद्धिकं द्रवत्वं स्यान्नैमित्तिकमतथा परं सांसिद्धिकं तु सलिले द्वितीयं क्षितितेजसोः। द्रवत्वं द्विविधं सांसिद्धिकं नैमित्तिकं चेत् द्वितीयं नैमित्तिकं। परमाणु जले नित्यम् अन्यत्र नित्यमुच्यते। जलपरमाणु द्रवत्वं नित्यम्, अन्यत्र पृथिवी परमाणादौ जलद्व्यणुकादौ च द्रवत्वम् अनित्यम्। यतः पार्थिवपरमाणौ विद्यमानाः एव गुणाः अनित्याः, तदपि किं पार्थिव यतः तत्रापि किं नैमित्तिकं द्रवत्वं तत्रापि अनित्यं पाकवशात् भवितुमर्हति खलु। ततः कुत्रचित् तेजसि कुत्रचित् पृथिव्याञ्च नैमित्तिकं द्रवत्वं। तत्र को वा नैमित्तिकार्थः, तदर्थमाह नैमित्तिकं वह्नियोगात् तपनीयघृतादिषु। तदेव नैमित्तिकं निमित्तं किं वह्नियोगः। अग्निसंयोगजन्यं नैमित्तिकं द्रवत्वं, तच्च सुवर्णादिरूपे तेजसि घृतजतु पृथिव्यां प्रभृति पृथिव्यां। जतु नाम ज्ञायते? जतु नाम किं? गम। द्रवत्वं स्कन्दनेः तन्निमित्तं संग्रहे तु ततो असमवायि कारणं। किं संग्रहे? सक्तुकादि संयोग विशेषे। नाम किं तद् चिपक्कना इति उच्यते खलु। कथमुच्यते? सक्तु ज्ञायते? सत्तु इत्युच्यते खलु। सत्तु पौडर भक्षयन्ति खलु। तत्र यदि जलं स्थाप्यते चेत् किञ्चित् चिपक् भवति, तदुच्यते। तत्र संग्रहे सक्तु इति संयोगविशेषे तद्द्रवत्वं स्नेहसहितमिति बोद्धव्यं। तत्र स्नेहः तेन द्रुतसुवर्णादीनां न संग्रहः। स्नेहं निरूपयति। स्नेहो जले सनित्योणौ अनित्यो नित्योणावनित्यो वयविन्यसौ तैलान्तरे तत्प्रकर्षात् दहनस्यानुकूलता। जले असौ स्नेहः, ननु पृथिव्यामपि तैले स्नेहः उपलभ्यते। न सौ जलीयः न चासौ जलीयः, तथा सति दहन प्रातिकूल्यं स्यादित्यत आह तैलान्तरेति तत्प्रकर्षात् स्नेहप्रकर्षात्। तैले उपलभ्यमानः स्नेहोऽपि जलीयः एव, तस्य प्रकृष्टत्वाद् अग्नेरानुकूल्यम्। अप्रकृष्टस्नेहं हि जलं वह्निं नाशयति इति भावः। नाम किमपि नास्ति। ते किं वदन्ति, जले एव स्नेहः खलु, तर्हि तैलं तु तिलं तु अस्ति पृथिवी द्रव्यं, तर्हि तिलात् निष्कृष्टमेव खलु तैलं, तर्हि तत्र जलत्वं तत्र स्नेहः अपि अस्ति, यतः तैलेनापि स्नेहः भवति खलु। नाम
पिण्डीभावः भवति खलु तर्हि इदं कथं युज्यते इति चेत् नास्ति तत्र गत जलगतांशः एव भवति तर्हि तैलं स्थापयामश्चेत् अग्निः वर्धते जलं स्थापयामश्चेत् अग्निर्नश्यति इदं सर्वं कथम् उपपद्यताम् इति चेत् तैले विद्यमान जलीये तैले यः संपृक्ततया विद्यमानं जलं तत्र विद्यमानस्नेहः प्रकृष्टतया भवति प्रकृष्टस्नेहवशात् तत्र वह्निः ज्वलति अत्र तु प्रकृष्टस्नेहः नास्ति इत्यतः एव तत् अग्निः नश्यति अतः उभयत्रापि जलगतः एव स्नेहः पृथिव्यां स्नेहः नास्ति सर्वत्र यत्र यत्र स्नेहः अस्ति वा न वा स्नेहः अस्ति इति कथं ज्ञायते यदि तत् पिण्डीभावः भवति चेत् स्नेहः अस्ति इति ज्ञायते तत् जलं वा भवतु दुग्धं वा भवतु अन्यद्वा भवतु कुत्र विद्यमानं स्नेहः विद्यमानः तद्गत जलांशे विद्यमानस्नेहः एव तत्र पिण्डीभावं प्रति कारणं भवति तर्हि एकं स्थापयामश्चेत् अग्निर्ज्वलति अन्यत् स्थापयामश्चेत् अग्निर्नश्यति इति चेत् यत्र ज्वलति इति अग्निः वर्धते इत्युच्यते तत्र तु प्रकृष्टस्नेहः अस्ति इति अभिप्रायः यत्र तु प्रकृष्टस्नेहः नास्ति यथा उच्यते खलु किं मालिक्यूल्स् क्वचित् बहु अत्यन्तं किम् अत्यन्तसन्निकर्ष संयोगवशात् किं भवति दट् इस् इन्फ्लेमबल् कदाचित् उच्यते खलु एवं नाम तूष्णीमहमेकम् उदाहरणं कुत्रचित् तथा मालिक्यूल्स् तेषां तथा यद्यपि इन्फ्लेमबल् मालिक्यूल्स् भवन्ति तथापि तेषां स्ट्रक्चर् किञ्चित् विप्रकृष्टमस्ति इत्यतः तत्र अग्निः न वर्धते इति यथा तद्वदत्रापि संस्कारं निरूपयति संस्कारभेदो वेगोऽथ स्थितिस्थापकभावने वेगस्थितिस्थापक भावनाभेदात् संस्कारस्त्रिविधः मूर्तमात्रे तु वेगस्यात् कर्मजो वेगजः क्वचित् कर्मज वेगज भेदात् वेगः द्विविधः शरीरादौ हि नोदनजनितेन कर्मणा वेगो जन्यते तेन च पूर्वकर्मनाशतः उत्तरं कर्म एवम् अग्रेपि विना च वेगं कर्मणः कर्मप्रतिबन्धकत्वात् पूर्वकर्मनाशः उत्तरकर्मोत्पत्तिश्च न स्यात् किमपि नास्ति कर्मज वेगः वेगज वेगः इदमपि ज्ञायते एव खलु किमपि नास्ति एकम् इतः एवं कुर्मश्चेत् अग्रे गच्छति तथैव अग्रे गच्छति देयर विल बी अ डोमिनो एफेक्ट इत्युच्यते तत् किं वेगात् वेगः इति यत्र प्रतिबन्धकः भवति तत्र न भवति तर्हि यः द्वितीयादिवेगाः सन्ति ते सर्वे वेगजवेगाः यदा शब्दशब्दः प्रथमशब्दः कर्मजः संयोगः तद्वदेव प्रकृतेऽपि यत्र तु प्रतिबन्धकवशात् अग्रे न गच्छति तत्र तु सः वेगः कर्मजवेगः इति उच्यते यत्र स्वयमेव गच्छति तत्तु वेगजवेगः यत्र वेगवता कपालेन जनिते घटे वेगो जन्यते इति वेगजवेगः एवमपि अवयवगतवेगात् अवयविनि वेगो जायते सः वेगजवेगः स्थितिस्थापकसंस्कारः क्षितौ केचिच्चतुर्ष्वपि अतीन्द्रियोऽसौ विज्ञेयः क्वचित् स्पन्देऽपि कारणं नोदनम् अनन्तरं नोदनं नाम किं शब्द अजनकः संयोगः नोदनम् इदानीं किमुच्यते स्थितिस्थापकस्य आकृष्टशाखादीनां परित्यागे पुनर्गमनस्य स्थितिस्थापक साध्यत्वम् इदं ज्ञायते एलास्टिसिटी चतुर्षु क्षित्यादिषु स्थितिस्थापकं केचिन्मन्यन्ते तदप्रमाणिकम् इति भावः अतः केवलं पृथिव्यामेव अस्ति असौ स्थितिस्थापकः क्वचित् आकृष्टशाखादौ अतीन्द्रियोऽसौ विज्ञेयः क्वचित् स्पन्देऽपि कारणम् स्पन्दः नाम किं स्पन्दनं नाम किं शब्दजनकः कर्मसंयोगः स्पन्दनं भावनाख्यस्तु संस्कारः जीववृत्तिरतीन्द्रियः उपेक्षानात्मकस्तस्य निश्चयः कारणं भवेत् तस्य संस्कारस्य उपेक्षात्मकज्ञानात् संस्कार अनुत्पत्तेः उपेक्षा अनात्मकः इत्युक्तम् उपेक्षा नाम ज्ञायते उच्यते श्रूयते तथापि न स्मर्यते अनन्तरं किमर्थम् उपेक्षा उपेक्षा संस्कारः नश्यति अतः उपेक्षा अनात्मकज्ञानेन जायते उपेक्षा अनात्मकस्य निश्चयः कारणं भवेत् अस्य सम्यक् खलु ये कक्षायां न शृण्वन्ति तेषां तु बुद्धौ किमपि न गच्छति इत्यतः तेषां ज्ञानं भवति चेदपि तज्ज्ञानं संस्कारं न जनयति अतः उपेक्षा अनात्मकं निश्चयात्मकं ज्ञानं भवेत् तेनैव संस्कारः जायते अत एव तदुत्तरमेव किञ्चित् स्मरन्ति
तेन उपेक्षान्य निश्चयत्वेन संस्कारं प्रति हेतुते इति भावः। ननु स्मरणं प्रति उपेक्षान्य निश्चयत्वेन हेतुत्वं तेन उपेक्षादिस्थले न स्मरणम् इत्थञ्च संस्कारं प्रति ज्ञानत्वेन हेतुता अस्तु इति चेन्न विनिगमनाविरहेणापि संस्कारं प्रति उपेक्षा अन्य निश्चयत्वेन हेतुतायाः सिद्धत्वात्। तथा च किं वदन्ति स्मरणं प्रति उपेक्षान्य निश्चयत्वेन हेतुत्वं तेन उपेक्षादिस्थले न स्मरणम् इत्थञ्च संस्कारं प्रति ज्ञानत्वेन हेतुतास्तु। उपेक्षान्य निश्चयत्वेन इति किमर्थं ज्ञानत्वेन एव भवतु। यत्र तु उपेक्षा अस्ति तत्र तु न जायते खलु। न तत्तु न जायते, तत्र तस्य संस्कारजनकत्व सामर्थ्याभावात् न जायते, अतः ज्ञानत्वेन लाघवात् भवितुमर्हति खलु इति चेत् तथा नास्ति। विनिगमनाविरहः तत्र उपेक्षा, यदि उपेक्षान्य निश्चयत्वेन स्वीकृत्य ज्ञानत्वेन अपि स्यात् तर्हि किं स्यात्, उपेक्षात्मकज्ञाने सत्यपि स्मरणानुत्पत्त्या किं भवति, कारणसत्त्वेपि कार्यानुत्पत्तिः इत्यादि दोषाः भवन्ति। अतः तत्र विनिगमनाविरहः तु उपेक्षान्य निश्चयत्वेनैव कारणत्वं वक्तव्यम्। कारणतावच्छेदकधर्मः उपेक्षान्यनिश्चयत्वम् इत्येव अङ्गीकर्तव्यम् इति उच्यते। किञ्च उपेक्षास्थले संस्कारकल्पनायाः गुरुत्वात् संस्कारं प्रति च उपेक्षान्यनिश्चयत्वेन हेतुतायाः सिद्धत्वात्।